जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः, द्वितीयः श्लोकः। अहिंसा सत्यम् अक्रोधः त्यागः शान्तिः अपैशुनम् दयाभूतेषु अलोलुप्त्वम् मार्दवम् ह्रीः अचापलम्। ओम। गीताचार्यः श्रीकृष्ण परमात्मा सार्जुनम् अस्मान् सर्वान् दैवासुरसम्पद्विभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, मां पुरुषोत्तम इति अवगन्तुं दैवीसम्पद्गुणाः आवश्यकाः भवन्ति। तदर्थं निम्नोक्तान् दैवीसम्पद्गुणान् वर्धयितुं प्रयत्नः कर्तव्यः। अहिंसा सत्यम् अक्रोधः त्यागः शान्तिः अपैशुनं भूतेषु दया अलोलुप्त्वं मार्दवं ह्रीः तथा इन्द्रियार्थान् प्रति अचपलत्वम्। अहिंसा मनसा वाचा कर्मणा वा कस्यापि हिंसा न करणीया। सत्यं यथा दृष्टं यथा श्रुतं वा तथैव वक्तव्यं। सत्यं परम् अप्रियं न वक्तव्यम्। कमपि दुःखितः न कर्तव्यम्। अक्रोधः यः कोऽपि अस्मान् प्रकोपयति चेदपि कुपितः न भवेत्। त्यागः कामप्रेरितकर्माणि तथा इन्द्रियसुखप्राप्तिकर्माणि यानि आत्मार्थं हितानि न भवन्ति तानि त्यक्तव्यानि। शान्तिः शारीरिक अनुशासनम् इन्द्रियनिग्रहः तथा बाह्यविक्षोभजनकपरिस्थितौ अपि अन्तः सन्तुलनपालनम्। अपैशुनं परस्य निन्दनम् अन्येषां हिंसाकारकसंवादः अन्येषां दोषान्वेषी न भवेत्। तेन अस्माकं मनः एव मलिनः भवति। अन्येषां सद्गुणेषु ध्यानम् अस्माकं मनः शुद्धं करोति। सर्वभूतेषु दया अर्थात् सर्वेषु जीवभूतेषु दयालुत्वम्। इन्द्रियार्थेभ्यः अलोलुप्त्वम् अर्थात् लौकिकविषयेषु भोगेषु वा अभिरुचिः न भवेत्। मार्दवम् सज्जनैः सह मैत्रीं कर्तुम् उत्सुकः तथा तैः सह सत्सङ्गं कर्तुं सदा सज्जः इत्यर्थः। विनयः दुर्विचारः यदा मनसि भवति तदा एव स्व अपराधबोधः भवेत्। इन्द्रियार्थान् प्रति अचपलत्वम् यदा लौकिकभोगाः विषयाः वा अस्माकं पुरतः भवति तदा तेभ्यः मोहिताः आकृष्टाः वा न भवेत्। श्रीकृष्णपरमात्मा एव पुरुषोत्तमः इति अवगन्तुं पूर्वोपेक्षगुणान् श्रीकृष्णपरमात्मा अत्र स्पष्टीकरोति। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः उपर्युक्तदैवीसम्पद्गुणान् वर्धयितुं प्रयत्नं कुर्मः। श्रीकृष्णपरमात्मा एव परमः पुरुषोत्तमः श्रीकृष्णपरमात्मा एव स्वयं श्रीमन्नारायणः इति विश्वासं कुर्मः। श्रीमन्नारायणप्राप्तिः एव जीवलक्ष्यम् इति मत्वा
श्रीमन्नारायणे एव शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दयाभूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। अहिंसा सत्यम् अक्रोधः त्यागः शान्तिः अपैशुनं दयाभूतेषु अलोलुप्त्वं मार्दवं ह्रीः अचापलम्। ॐ अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दयाभूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः
एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्वा वयं नारायणास्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanaastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवं ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये।